हरिः ॐ आकृष्णेन रजसा वर्तमानो निवेशयन्नमृतं मर्त्यं च हिरण्येन सवितारथेन देवो जातिभुवनानि पश्यन् गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुस्साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। सद्गुरु साईनाथ देवताभ्यो नमः। सायं पूजनार्थे चरणकमलेभ्यो नमः। चन्दनं समर्पयामि रेताखाड्रितधामाग्निर्गन्धर्वस्तस्योखदयोऽप्सरसो मुदो नाम स न इदं ब्रह्मक्षत्रं वादु तस्मै स्वाहा वाट्टाभ्याः स्वाहा। चन्दनं समर्पयामि चन्दनस्योपरि अक्षतां समर्पयामि।